श्री गणेशाय नमः श्री शिव महिम्न स्तोत्रं स्म पुष्पदन्तवाचम महिम्न परम विदुशो यज्ञ सदृषी स्तेर ब्रह्मादि

सकस्य स्तोतव्य कतिविध गुण कस्य विषय पदे पर्वाची ने पटति न मन कस्य न वच मधुस्फीता तव ब्रह्म किंवा मम्ेताुण स्मिन पुण्य नवता पुनामीस्ंपुर बुद्धिता तवैश्वय रक्षा वस्तुस्तम ऋषु गुण भिन्नासु तनुषु अभव्या विहनंतु यात्रोष्यु विदधते यही के जड़धिया सखलु मुपायस्ति की मुपायस्तिभुवनु किमाधारोधादा सूरजिके मुपादाने इच्छम् अतर्क्ये श्वर्ये कोयन्वसर दुष्टो हतधिया

यतो मंदस्ता प्रत्यमरवर संशेरत मे तयी सांख्योग पशुपतिमत वैष्णवि प्रभिने प्रस्था पर मद्यमीति चुचीना वैचि ृणामेको गम्यस्त्वमसि पयसामरण महोक्षः खट्वाङ्गम् परशुरजिनम् भस्मफणिनः कपालञ्चेती यत्तव वरदतन्त्रोपकरणम् स्यास्तान्तानुभिम् ददपितु हि स्वात्मा राम विषयम् युगतृष्णा भ्रमयति ध्रुवम् कश्चित् सर्वं परोद्ध्रव्याद्ध्रव्ये जगति गदतिव्यस्तविषये समस्तेत्येतस्मिन् स्तुयि जिर्हेमि त्वान्न खलु ननु धृष्टामुकरता कवैश्वर्य यत्नाद्यदुपरिविरिञ्जिर्हरिरधः भरगुरु भरगुरुगृणद्भ्याम् गिर्शयत्

अधश्चक्रे बाणः परिजनविधीय त्रिभुवनः न तच्चित्रम् तस्मिन्वरि रसितरित्वच्चरणयोर् न कस्याप्युन्नत्यै भवति शिरसस्त्वय्यवनतिः अकाण्डब्रह्माण्ड विधेय्या विशु संहृतवत सतलमा सह कंठे तव न कुरुदे न शिमो विकारो श्राघ्यो भुवन भय भंग व्यसनी न सिद्धाथ स र्तम् ते नित्यै जगति जयिनो यस्य विशिखाः स पश्यन्नीषत्वा नितरसुरसाधारणमभूत् स्मरः स्मर्तौ ज्यात्मा नहि व शिशुपथ्यः परिभवः मही पदौ निष्णोर्भ्राम्यद्भुजपरिघरुगुणग्रहगणम् मुहुर्गौर्दौ स्थैयात्यनिभृतजकाकारितका जगद्रक्षायैत्वन्यकसि ननु वामैव विभुता वियद्व्यापीतारागणगुणितफेनोद्गमरुचिः प्रवाहो वारायः

विधक्ष्योस्ते कोऽयन्त्रिपुरतृणमाडम्बरविधि विधेयैः क्रीडन्त्यो न खलु परतन्त्रा प्रभुधियः हरिस्ते साहस्रम् कमलबलिमाधाय पदयोर् यदेको नेतस्मिन् निजमुदहरन्येक्रकमलम् गतो भक्त्युद्रेकः णतिमसौ चक्र वकुषा प्रयाण रक्षा यित्रिपुर हर जागरती जगता क्रत सुक् जाग्रतमसी फल योगे क्रतुमताकर्म प्रध्वस्तम फल कि पुषाराधन मृत अतस्त सन्ते चक्र तो प्रतिभुव श्रद्धा श्रद्धान वध्वा दृढ़ परिकर कर्म सूजना क्रिया दक्षो दक्ष ग्रतुपति रधीश्वर स्तम्भृतां रुषीनामा तिज्जम्म शरणदसदस्या सुरगना हा ग्रतु भ्रष्टवत्त ग्रतु धर्म कर्त्तु श्रद्धा विदुरम विचाराय यही मथा प्रजानाथनाथ प्रसभम भिक्षां दुहितरं गतो रोहिंधु दामुरी रमयुष्म रुष्यस्य वपुषा धनुष्पाने यापन्दिवम अपि सपत्राकुतममुन सन्तीद्यापित्यजतिनमृग व्याधरभसः स्वलामण्याशंसाधृतधनुषमहन्नाय तृणवत् पुरः दृष्टम् दृष्ट्वा पुरमधनपुष्पायुधमपि यदि स्त्रीणन् देवीयमनिरतदेहार्धघटनात् अविकित्वा मद्धाबत वरद मुग्धा युतयः स्मशानी स्वा पीडा स्मरहर पिसाच सहचरास चिता भस्मलेप श्रगपिंड करोति परितरह अमंगल्यं शीदन्तव भवतु नामैव तथा विस्मर्तृण वरद परमं मंगलमसी मन प्रत्यचिते सधमधायातमु प्रहुषद्रोमा प्रमद सलित्सितृश यदा लोक्यादिम्ज्जाए भट्टन्तस्तत्त्वं किमपि यमिनस्तत् किल भवान् त्वमर्कस्त्वं सोमस्त्वमसि पवनस्त्वं हुतवहस्त्वमापस्त्वं व्योमत्वमुधरणिरात्मा त्वमिति च परिच्छिन्नामेवं त्वयि परिणता न विद्मस्तत्तत्वं वयमिहतु यत्त्वं न भवसि त्रयीं तिस्रो वृत्तिस्त्रिभुवनमथोत्रीनपि सुरा नकाराग्यैर्वर्णैस्त्रिभिरभिदधत्तीर्णविकृती तुलीयन्ते धामध्वनिभिरवरुन्धानमनुभिः समस्त यस्तम् त्वाम् शरणदगृणात्योमिति पदम् भवो रुद्रः पशुपति रथो ग्रस सह महास तथा धीमेषाना वितियद विधानाष्टकमिदं अमश्मिं प्रत्येकं प्रवचरति देवশ্রুতিरपि प्रियायस्मेधामे प्रवीतं नमोस्य नमो ने दृष्टाय प्रियदवद च नमो क्षोिष्ठा स्मरि नमः नमो वर्षिष्ठा त्रिनय नयिष्ठा नमः नम सर्वस्म तदमी सर्वाय बहुल रजसे विश्वोत्पत्तौ भवाय नमो नमः प्रबलतमसे तत्संहारे हराय नमो नमः जनसुखकृते सत्त्वोद्धृप्तो मृडाय नमो नमः प्रमहसि पदे निस्त्रैगुण्ये शिवाय नमो नमः वृषपरिणतिचेतः एष वश्यं क्वचेदं क्वच तव गुणसी मोल्लङ्घिनी शश्ववृद्धिः कीति च पितम मन्धी भक्ति राधाः वर्ण चरण योस्ते वाक्य पुष्प पहारम् असि पात्रे सुरतरु शाखा लेखनी पत्र मुरवी लिखति अधिग्रहीत्वा शारदा सर्वकालम्

पठति परम भक्त शुद्धचि कुमार शिवलोके सिवलोके प्रचुरतरधनायु पुत्रवा जल तो रहा ूर्धनिवद्धवन् Yeah रसवक्त्र गीतै यः शम्भुपूजन परं पठति प्रदोषे तस्य स्थिरां रथगजेन्द्र गजेन्द्र तुरङ्गयुक्ताम् लक्ष्मीं सदैव सुमुखीं रजलानि शम्भुः इति श्री श्रीरावनन्दौ श्रीशिवताण्डवस्तोत्रम् सम्पूर्णम् श्रीकृष्णार्पणमस्तु श्रीगुरुचरणारविदार्पणमस्तु tell me स्तोत्र सम्पूर्णम् श्रीकृष्णार्पणमस्तु श्रीगुरुचरणानन्दार्पणमस्तु यद् श्रीशिव पञ्चाक्षरस्तोत्रम् नागेन्द्रहाराय प्रिलोचनाय अस्माकरा श्वर प्रपदाथ महेश्वराय मन्दाय पुष्पबहुपुष्प सुपूजिलाय तस्मै मकाराय नमः शिवाय शिवाय गौरी वदनाब्ज वृन्द सूर्याय दक्षाध्वरनाशकाय श्रीनीलकण्ठाय वृषध्व तस्मै शिकाराय नमः शिवायुशिषकुम्भोद्भवगौतमाय मुनीन्द्रदेवाजितशेखराय चन्द्राङ्ग्वानरलोचनाय तस्मै वकाराय नमः शिवाय यक्षस्वरूपाय जटाधराय पिनाकहस्ताय सनातनाय दिव्याय देवाय दिगम्बराय तस्मै अकाराय नमः शिवाय पञ्चाक्षरमिदं पुण्यै यः पठे शिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते इति श्रीमद्मन्महंसपर्यकाचार्य श्रीमच्छङ्कराचार्य विरचितम् श्रीशिवपञ्चाक्षरस्तोत्रम् सम्पूर्णम् श्रीकृष्णार्पणमस्तु श्रीगुरुचरणारविन्दार्पणमस्तु यदक्षरपदभ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं देव प्रसीद परमेश्वर प्रसीद परमेश्वर प्रसीद परमेश्वर